नैव पाप्मनां नाशः तत्र सकृत उच्चारणं किं सकृत उच्चारणं कदानीं स्यात् दीक्षा समये तस्मात् दीक्षातः पूर्वं शिष्येन कदानीम् अपि न उच्चारितम् प्रथमवारं यदानीम् अघोरमन्त्रस्य उच्चारणं करोति तदानीं तस्य तावत्पर्यन्तानाम् उपचितानां पाप्मनां नाशः भवति एवमेव इहापि तस्माद् युज्यते एव एतद्वैश्वानरोद्देश्यकत्वं प्राणाग्निहोत्रस्य वैश्वानर उद्देश्यकत्वं युज्यत समीचीनं वर्तते। तो एतावता वैश्वानरोद्देश्य उद्देश्यत्व उद्देश्यक आहुति आधाराग्नित्व कल्पना यत् वादिना आशंकतं तत् एतावता निर्मूलितम्। इदानीं प्रदूयन्त अस्य सर्वादौ अस्य वैश्वानर विद्यायाः ज्ञानस्य किं फलम् उपासनायाः फलं केषाञ्चित् मते तत्र अर्धवादः भवति लोकानां प्रवृत्तिनिमित्तं लोका अत्र प्रवृजिता भवेयुः इति कृत्वा अस्य फलम् अपि श्रुतिः ब्रवीति किन्तु मतान्तरे य एवं विद् अर्थात् य एवं जानाति तस्मान्तु हैवं विद् यद्यपि चाण्डालाय उच्छिष्टं विधि यदपि चाण्डालाय उच्छिष्टं प्रयच्छेद विद् उपासकः तद्यथेका यथा इशिका भवति सीक् इति देशभाषायाम् इशिकात् तूलम् अग्नौ प्रोतं प्रदूयेत तत्र प्रदहेत एवं प्रदूयन्त यत् ईशिकातूलम ये कश्चित् ये कार्पास इत्यादि वद्भवति ईशिकातूलम कश्चित् तूल इत्यस्यैव पर्यायः तत् वह्नौ दत्त्वा तत्क्षणात् एव तत् भस्मसात् भवति एवमेव सर्वे पाप्मानाः प्रदूयन्त एकं फलम् द्वितीयं फलनिर्देशानन्तरं तस्माद् एवं विद्यदपि चाण्डालाय उच्छिष्टं प्रयच्छेद आत्मनिहैवास्य तद् वैश्वानरे हुतं स्यात् वैश्वानरे यः वैश्वानरे प्रत्यगात्म बुद्धिमान् स यदि चाण्डालाय अपि उच्छिष्टं दद्यात् तत् उच्छिष्टं नाम अमेध्यं हविः अपवित्रम् अपवित्रे स्थलेपि यदि हुनेत तत् किं भवति वैश्वानर एव हुतं स्यात् वैश्वानरस्य सर्वात्मकत्वम् और आत्मनः अपि वैश्वानरात्मकत्वं येन उपासितं यः उपासते उपासीनः तस्य एवं विधा फलं प्रोक्तं वैश्वानरोद्देश्यत्वं प्राणाग्निहोत्रस्य व्यञ्जितम् तत्र वैश्वानर इति सप्तमी समं ब्राह्मणे दानम् इति वद् उद्देश्यार्थम् वैश्वानरे हुतं वैश्वानरे सप्तमी समं ब्राह्मणे दानम् इति वत् उद्देश्यार्थः वैश्वानरे हुतं वैश्वानरे हुतं सप्तमी तत्र भवति चाण्डालाय इति चतुर्थ्योपासका चतुर्थ्य उपक्रमात् चाण्डालाय इति चतुर्थी वैश्वानर इति सप्तमी और न तो आहवनीये जुहोति इति सप्तमी वद आधारार्थे इति न विरोधः अतएव एवं स्वप्रकरणाम्नात् साधकान्तरसमुच्चयार्थसूत्रे चकार इति सर्वम् अनवद्यम् इति न कापि बाधा तैत्तिरीय एनं परमेश्वरम् अस्मिन् उपासकशरीरे प्राणाहुतिवेलायां भोक्तृतया शिवो मा प्रविश अप्रदाहाय स्वाहा प्रभु प्रीणाति विश्वभुक् विश्वं प्रीणाति विश्वभुक् इति च आमनति अतः सकलाचार्यमतेन न्यायेन च जठराग्नि रूपेण परमेश्वर एव आराध्यः प्राणाग्निहोत्रेण इति समीचीनं वैश्वानरादिकरणं समाप्तिम् अगात् इति श्रीकण्ठशिवाचार्य विरचिते ब्रह्ममीमांसाभाष्ये प्रथमाध्यायस्य द्वितीयः पादः श्वतः तृतीयः पादः आरभिष्यामः ये अस्य विरदः वर्तते शिवातिवादि मूर्धन्य शिवदर्शनस्य
स्थापन धुरंधर सकल देव भू देव प्रतिष्ठापक श्रीमच्चिन्न वोम भूपाल हृदय कमल कुहर विहरवाण श्री सांब सदाशिव प्रेरित सांब शिव प्रेरित श्रीमद भरद्वाज कुल जलाधि कौस्तुभ श्री विश्वजित याजी श्री रंगराजा ध्वरिवर सूनो रंगराजा ध्वरज सूनो। ये रंगराजा ध्वर किम वेदांत परिभाषा कार होगा। अप्पय्य दीक्षितस्य कृतौ श्रीकंठाचार्य विरचित ब्रह्म मीमांसा भाष्य व्याख्याया शिवादित्यमणिदीपिकाया शिवार्कमणिदीपिका इति अपर पर्यायः शिवादित्यमणिदीपिकाख्यं प्रथमाध्याय तृतीयः पादः। तो अन्यत् ये सर्वं भगवत्पादमतीपि कोन आत्मा किं ब्रह्म इत्यादि तत् प्रायशः सर्वमेव प्रादेशमात्रम् इत्यस्य परमात्मनः तस्य प्रायशः एकशरीरं मे एव अर्थः उभयत्र प्राप्यते। तैत्तिरीय शाखायां पुरुषार्थं प्राणाग्निहोत्रं परमेश्वर दैवत्यम् इति प्रागंगुष्ठाधिकरणे प्रसादितम्। तत्सामान्याद् इदमपि तथैव सूत्राशयम् आविष्करोति तैत्तिरीयाः। एतदुपयोगितया एव कर्मदेवता विचारात्मकम् अपि तदधिकरणं यः शास्त्रे प्रवर्तितं ननु तैत्तिरीय शाखायां स्वतन्त्रं प्राणाग्निहोत्रम् आम्नात् तत्र वैश्वानर विद्यया तस्य कश्चित् सम्बन्धः न प्रदीयते नास्ति। छन्दोग्ये तु वैश्वानर विद्यांगम् अतो नैमित्तिक विकार युक्त्यद् दर्शन रूपायाः अभ्युदय इष्टेः पशुकामेष्टि विशेषस्य च समानश्रुतित्वेपि क्वचित् पयसि प्रदेय नान्यत्र ये अस्माभिः विचारितम्। रामानुजमते विषयवाक्यं समानमेव वैश्वानरपरतया इति शक्यनिर्णयः उत न इति संशयः। वैश्वानरशब्दस्य जाठराग्नौ महाभूततृतीये देवताविशेषे परमात्मनि च वैदिकप्रयोगदर्शनात्। तो चकारेण भूत महाभूततृतीये वह्नितत्वे अग्नितत्वे और परमात्मनि च वैदिकप्रयोगदर्शनात् अस्मिन् प्रकरणे सर्वेषां लिङ्गोपलब्धेश्च अशब्दनिर्णय इति पूर्वः पक्षः। को न आत्मा किं ब्रह्म इति सर्वेषां जीवानाम् आत्मभूतं ब्रह्म किम् इति प्रक्रमात् उत्तरत्र परमा आत्मा न वैश्वानरम् इति शब्द ब्रह्मस्थाने सर्वत्र वैश्वानर प्रयोगाच्च वैश्वानरात्मा सर्वेषां जीवानाम् आत्मभूतं परं ब्रह्म विज्ञायत इति सिद्धान्तः। सूत्रार्थस्तु वैश्वानर शब्दनिमित्तः परमात्मा अनेकार्थ साधारणस्यापि तस्या अस्मिन् प्रकरणे सर्वात्मत्वम् इति परमात्म साधारणैर् विशेषणैः विशिष्यमाणत्वात् विशिष्यत इति विशेषः। आनन्दतीर्थमते यत्वेतयैवमित्य इत्यादि छान्दोग विषय छान्दोग्य वाक्य छान्दोग्य वाक्यमेव विषयः। अत्र वैश्वानरादि शब्दवाच्यो अग्निर्वा विष्णुर्वा इति संशयः। अयम् अग्निर्वैश्वानरः तत् प्रथमम् आगच्छेत् तद् होमीयम् प्रथमम् आगच्छेत् तद् होमीयम् येनेदम् अन्नपच्यते इत्यादि वैश्वानर श्रुति श्रुतिहोत्रम् श्रुति होमात् होमात् श्रुति होमात् श्रुति होमात् होम आधारत्व वक्तृत्वादिलिंगैः लिंगैर लोकप्रसिद्धि अग्निसूक्तादि व्यवस्था विरुद्धापत्तिश्च वैश्वानरादि शब्द
वैश्वानर शब्द अ, वैश्वानर शब्द पूर्वं जाठरार्थकत्व वैश्वानर शब्दस्य अभ्युपेत्य जाठरोपाधि जाठरप्रतीक वा ब्रह्मोपास्यम् इति अभिहितम्। विनैव उपाधिकल्पस्य उपाधि कल्पना साक्षादेव परमात्मोपासना परिग्रहे विरोधाभावः जैमिनिराचार्यो मन्यत इति। तो अच्छा, वाचो अग्नि अग्निरेव इति पूर्वपक्ष आत्माना आत्मान वैश्वानरम इत्यादि इति आत्मविशेषणात् अहं वैश्वानरो भूत्वा इत्यादि प्राणापान समायुक्ता पचतुर्विधम इति स्मृतिः स्मृतिः समानाख्यानात् उदाहृत प्रकरणलिंग लिंगादि सर्वेषां पदानां विष्णौ एव मुख्य सिद्धान्ति तत्वात् मुख्य वृत्तित्वस्य सिद्धान्ति तत्वात् सर्वत्र तत्तत् शब्दानां तत्तदन्तर्यामि परतया विष्णोः तद्स्थत्वानुस्मरणेन सूक्तव्यवस्थोपपत्तेश्च वैश्वानरादि शब्दवाच्यो विष्णुरेव इति सिद्धान्तः। सूत्रार्थस्तु वैश्वानरः यस्वैतम् इत्यादि वाक्यगत वैश्वानरादि शब्दवाच्यो विष्णुः विष्णुरेव न तो अग्निः। कुतः? साधारण शब्द विशेषात् अग्नादि अग्ना विष्णोः साधारणस्य वैश्वानर शब्दस्य आत्मनः वैश्वानरम् इति आत्मशब्देन विशेषितत्वात्। अच्छा, अस्मिन् प्रकरणे अस्मिन् सूत्रे वैश्वानरः विष्णुरेव न तु अग्निः। अतएव न देवता भूतं च अतएव तेजोभूत न वैश्वानर शब्दः वाच्यः न भवति। अतएव न देवता भूतं च अतएव निरवकाशात्म शब्दादिहेतोरेव देवता अग्न्यादिरूपा और च तदभिमानी अमान तेजोभूत च न वैश्वानर शब्दवाच्यः न भवति किन्तु विष्णुरेव भवति। कस्य? एतेषां मध्वगौणीयानां श्रीकंठाचार्यमते भगवदुपादीय भाष्यरीत्या तु लिंगोपास्य ब्रह्मावबोधका प्रोक्तः। रामानुजमते तु अस्फुट जीवादिलिंग को गतितः तीर्थरान मदरीत्या अभिहितश्च लिंगपाद इति। अभिहितश्च लिंगपादः अत्र अस्माकं मतेऽपि श्रीकंठाचार्यमतेऽपि लिंगवाक्योपारस् उपास्य अस्पष्टलिंगवाक्य उपास्य ब्रह्मावबोधकः। ये द्वितीयः पादः सूत्रार्थचंद्रिकायाम् आद्यध्याये अनतिस्पष्टलिंगः। तो एवं द्वितीयाध्यायस्य अस्पष्ट अनतिस्पष्टलिंग अर्थात लिंगस्य विचारः क्रियते। तो परमेश्वर एव द्यो भुवादि आयतनम तमेवैकं जानथ आत्मानम् इति आत्मशब्दात् सूत्रात्मनो वायोरपि आत्मशब्दवाच्यत्वे को दोषः इत्याह। प्रथमं सूत्रं किमासीत्? ये
द्युभुवायतनम शब्दात्। इह पादे स्पष्टास्पष्ट ब्रह्मलिंगानां वेदांतवाक्यानां विचारः। पुरा स्पष्टलिंगानां अस्पष्टलिंगानां स्पष्टास्पष्टलिंगानां वेदांतवाक्यानां विचारः प्रसंगात् अधिकारिलोपणं च क्रियते। द्युभुवायतनं स्वशब्दात् यस्मिन् द्यौः पृथिवी चान्तरिक्षं मोतो मनसः प्राणैः सर्वैः तमैवैकं जानद आत्मानमन्यावाचो विमुञ्चथ अमृतस्येष श्रीतुः इति यस्य विषयः श्रूयते मुण्डकोपनिषदि। अत्र श्रुतौ तु द्युभुवादि आधारभूत आधारतया श्रूयमाणः परमेश्वरः अन्यो वायुः एवं सति परमेश्वरादन्यो वायुरेव द्युभुवादाधार इति गम्यते। वायुना वै गौतमसूत्रेण यं लोकः सर्वाणि च भूतानि सन्त्रिविधानि भवन्ति इति श्रुतौ तस्य सर्वाधारत्वमुच्यते इति प्राप्ते ब्रूमः परमेश्वर एव द्युभुवाद्यायतनं तमैवैकं जानथ आत्मानम् इति आत्मशब्दात्। तमैवैकं जानथ आत्मानम् अन्यावाचो विमुञ्चतः इति आत्मशब्दात् सूत्रात्मनो वायोरपि आत्मशब्दवाच्यत्वे को दोषः इत्यतः आह। सूत्रात्मनः वायोरपि आत्मशब्दवाच्यत्वे निर्दोषत्वं मुक्तोपसृप्य व्यपदेशात् पुण्यपुरुतानां नामरूप विमुक्तानां मुक्तानां प्राप्यतया व्यपदेशात् च परमेश्वर इव द्युभुवा यायतनम् इत्यस्य विचारः श्वः भविष्यति। जी बहू अच्छी ये किं पठ्यते अद्य। विंशति अधिकं द्विशतं श्लोकं वर्तते स्वामिभ्यः। अद्य भवान् विलम्बेन सम्प्राप्तः शर्ममावाग। शर्मा जी सन्ति किम्? आचार्य शरणकमलेभ्यो नमो नमः। मार्गे अस्मि आचार्य, कर्तुं शक्नोमि। प्रत्यमुष्य भवति काल्यसौ इति अस्माभिः यः विचारितम्। आकाशद्वये कालीरूपं हास्यास्पदम् इति शिष्यबुद्धिवैषद्याय समुपवर्णयन् आकाशद्वये देव्याः रूपं हास्यास्पदम्। हास्यास्पदं नाम न संभवति। आकाशद्वये चिन्नभसि और स्थूले नभसि माययावृत्यै कालीयसि परैः त्वमीक्षिताः परैः अन्यैः जे भवत्याः स्थूलं रूपं एभ्यः परदरं यः भूताकाशात् परमाकाशात् चिदगगन चिन्नभसि चिदगगन चिदगगने ये माययावृत्तेः भवतीं अधिगन्तुं न शक्नुवन्ति ते हास्यास्पदा। खे बहिर्घनवृते रुचिस्तमो हारिणी वहसि हास्यरूपताम् त्वं च चिन्नभसि माययावृते तद्धि काल्यसि परैस्त्वमीक्षिता। तो हास्यरसावलम्बनं तां वहसि धारयसि। कृष्णवर्णत्वं हास्यतां हास्यरूपतां हास्यं भवति श्वेतवर्णं। क्यों जी गर्गमावागा हास्यरसस्य रूपं श्वेतवर्णं भवति। जी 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 स्वागत। खे बहिर्घनवृते रुचिस्तमो स्वतः निबिड़तमसि तमसः हारिणी या हास्य रूपताम अर्थात श्वेत धवल रूपताम। अत्र चिदगगने कृष्णवर्णे चिदगगने
पूर्णं चन्द्रं चिद्गगने चन्द्रं निस्तरङ्गं तत्र चन्द्रं कल्प्यताम् तत्र बहिर्घनवृते रुचिः बहिर्घनवृते खे बहिर्घनवृते बहिः मेघादिभिः आच्छन्नः इदानीं तमसा सम्पृक्तः निर्मलः निर्मलश्चन्द्रः प्रतीयते तस्य तमसः हारिणी तमसः अपसारणेन निर्गमनेन भवती हास्यरूपतां धवलिमां वहति धवलिरां वहति अति घसमर ये हास्यरूपसी कश्चित् सङ्ग्रहश्लोकः वर्तते अस्य हास्यरसस्य श्वेत धवलरूपत्वं त्वं च चिन्नवसि माययावृते तद्हि काली परैः त्वमीक्षिता तो चिन्नवसि माययावृते चिन्नवसि परैः त्वमीक्षिता अर्थात प्रमेयाकारतां गताः तत्र प्रमेयाकारतां नाम परैः कथं भवति परैः अन्यैः परमसाधते तो यद्यपि भवत्यापि सुसंविदाकारतया अवस्थितिर्वर्तते मर्षात्मिका भगवती वर्तते तथापि परमेश्वरा विना भावभूता वर्तते किन्तु प्रमेयाकारतां गताः भवती कदानीं भवति यदानीं भवत्याः परैः चिन्नभसि यदानीं मायया वृता मायया चिन्नभसि मायया संकोचमापन्ना तदानीं परैः किं भवति परैः ईक्षिताः अर्थात् प्रमेयकोटौ भवति अवतीर्ण ये क्वचित् महार्णवे कस्मचित् तन्त्रविशेषे महानिर्वाणतन्त्रे कृष्णवर्णत्वं श्वेतपीतादिको वर्णो यथा कृष्णे विलीयते प्रविशन्ति तथा काल्यां सर्वभूतानि शैलजे यथा श्वेतपीत इत्यादि वर्णवैचित्र्यं कृष्णवर्णे प्रविलीयते एवमेव काल्यां सर्वभूतानि प्रविशन्ति अतस्तस्या कालशक्तिर्निर्गुणायाः निराकृतेः हितायाः प्राप्तयोगानां वर्णः कृष्णो निरूपितः ये काली श्वेतवर्णा कृष्णवर्णा कथं कि निर्गुणायाः निराकृतेः हितायाः प्राप्तयोगानां वर्णः येन योगः अर्थात् गुरुक्रमेण यः आद्यायाः उपास्तौ दीक्षिताः तेषां कृते कृष्णवर्णा इति श्यामवर्णा निरूपिता योगवासिष्ठे शिवयोर्व्योमरूपत्वादसितं लक्ष्यते वपुः त्रिपुरा सारसमुच्चयेऽपि तस्या नीलवर्णत्वम् मोक्षे साक्षादभेताम्बो गगननिभां भावये द्वद्दिगम्याम् अन्यत् च कालसङ्कलनात् काली सर्वेषामादिरूपिणी कालत्वादादिभूतात् आद्या काली इति तीयते मन्त्रमहार्णवे ध्यानश्लोकेऽपि श्यामाङ्गीं कृतमेखलां शवकरैर्देवीं भजे कालिकाम् ज्ञानिनां साधकानां युताः सारस्वतप्रकाशयुतायाः ज्ञानिनां सारसप्रकाशयुतायाः विद्यात्वेन शुभ्रवर्णत्वमेव भासते भावनाप्रकर्षात् येन येन स्वरूपेण भाव्यते तस्य तन्वै इति कल्पनातो परां चण्डी शक्तिं वर्णयन् स्तौति द्वादशात्मरविकालघस्मरी द्वादशात्मरविकालघस्मरी कालकालि शिवभूमिकावरा कालकालि शिवभूमिकावरा यादृशी भवसि चण्डि तादृशीं यादृशी भवसि चण्डितादृशीं त्वां विदुः कलितकल्पना पराम् त्वां विदुः कलितकल्पना पराम् वस्तुतः देव्याः शक्तिः कल्पनातोऽपि परा कलितकल्पना परां किन्तु यादृशी भवसि चण्डीः यादृशी उपासकस्य मनोवृत्त्यनुसारिणी वस्तुतः द्वादशात्म रविकालघस्मनि द्वादशात्म रविः कालात्मकः ये द्वादश राशिचक्रात्मकः यद्वा षण्डवर्ज द्वादश स्वरात्मकः रविः सूर्यमण्डलं तं भक्षयते आत्मसात् करोति
आपीनम आतंग पतंग चक्रम कालकाली शिव भूमिका वरा वरा श्रेष्ठा या शिव भूमिका विभजिषि यदानीं कालम घस्मरी कालम कवलयति और द्वादशात्म रवि लक्षणाम कालम कवलयति द्वादशात्म इत्युक्ते षोडशात्मा चंद्रमा तत्र सर्वेषां काल अवयवानाम् एकमुष्टम् एव भगवती तत्र कवलीकारम् एकमुष्टम् एव सर्वं यदा रक्तबीजं रक्तबीजं भगवत्या रक्तबीजः जिज्ञे विस्तारितानना सर्वेपि एक युगपत्तेव सर्वेपि रक्तबीजानां सर्वेषामेव कवनं किं गगने गिलिता समस्ता सर्वेपि रक्तबीजाः एकमुष्टमेव सकृदेव भगवत्याः अशिता कबलीकृता तो यादृशी भवसि चण्डी तादृशीं त्वां विदुः तो तत्र यादृशी भवति यदि यावत् कलितकल्पना परां कल्पनायाः यत्र मनः बुद्धिः इत्यादि भावगोचरा यथा पुरा प्रोक्तं तत्र किम् उपासकानां यथा भगवती यदानीं दृश्याकारतां प्राप्नोति परैः त्वमीक्षिताः तद्धि चिन्नवसि यदानीं मायया आवृता यदानीं भवति तदानीं प्रमेयकोटौ अवतरति तदानीं शून्यप्रमाता मायाधस्तनीय तत्र अस्य अविद्यासन्ततिरूपेण मायासन्ततिरूपेण भवति भगवती तत्र विराजमाना किन्तु यदानीं द्वादशात्मरवि काल इत्यादीन् आत्मसात् कृत्वा शिवभूमिकां प्राप्नोति तदानीं हे चण्डी त्वं यादृशी भवति तादृशीं कलितकल्पना परां कल्पनायाः अतीता अर्थात् विकल्प संस्कारात् ऊर्ध्वं निर्विकल्प रूपेण निर्विकल्पः भवति उन्मनी मनसातीतावस्थायाम् उन्मनी दशायां सम्प्राप्य यादृशी भवति तादृशीं त्वां विदुः तव भक्ताः उपासकाः योगिनः कालं कलयित्वा आत्मसात् कृत्वा यथा भवति प्रतीयते तथा स्वात्मा भेदेन तव उपासकाः त्वां प्रत्यभिजानन् तो शक्तिरेव तज्ञप्ता उपायः शक्तिः स्वयं स्वात्मानं यदा ज्ञापयति इत्येव उपायः यथा लोकेन दीपस्य किरणैर्भास्करस्य वा ज्ञायते दिग्विभागादि तद्वत् शक्त्या शिवप्रिये भास्करस्य किरणस्य निज प्रवेक निचोलित मणिवत निज प्रभा प्रवेक निचोलित मणिवत मणिः कथं ज्ञायते मणिस्वरश्मि प्रवेकेन निचुलितः मणिः स्वप्रकाशात्मना स्वयं स्वात्मानं मणि रूपेण स्वयं भासमाना भवति एवमेव यथा स्व आलोकेन यथा दीपकः ज्ञायते भास्करः किरणैः ज्ञायते एवं दिग्विभागादि शक्त्या दिग्विभागादिकं यथा भास्करस्य किरणैः ज्ञायते तद्वदेव शिवः शक्त्या एव ज्ञायते तर्हि एव प्रोक्तं तत्र स्पन्दकारिकादौ तं स्वशक्तिचक्र विभवं प्रभवं शङ्करं नुमः स्वशक्तिचक्र विभव प्रभवं शङ्करं नुमः नो चेत् शक्तिचक्र विभवम् अन्तरेण शिवः स्वसंविदाकारः स्वप्रकाशात्मा वा इति केन ज्ञायते शक्तिः यथा स्वात्मानं ज्ञापयति स्वात्मानं ज्ञापयित्वा यथा शिवं ज्ञापयति तथैव भवति तदैव भवति शिवस्य अभ्युपगमः यतो वाचो निवर्तन्ते अप्राप्य मनसा तत्र वाचां तु तत्र गतिरेव नास्ति वाचां गतिः यानुच्चार्या विशेषतः तृतीयायां मात्रायां वाचां विसर्जनं भवति अर्धमात्रा सिता नित्या या अनुच्चार्या विशेषतः ततः परं यत् उच्चारः भवति उच्चारणं भवति तद् जिह्वाग्रे वर्णादिसम्बन्धेन वर्णानाम् उच्चारणं न भवति तत्र वायोः ऊर्ध्वं सञ्चारः भवति
मूल नाभि मूल कंद नाभि हृदय कंठ तालु भ्रूमध्य ललाट इत्यादि इत्यादि ललाट नादनादांत शक्ति व्यापिनी पुल्मनी सवना पर्यंतम द्वादशांत पर्यंतम यह उच्चार तत्र वाचां कश्चित् व्यापारः एव नास्ति प्रत्युत वचनेनैव तत् विखण्ड्यते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनंदं ब्रह्मणो विद्वान् न बिभेति कुतश्चन न तत्र वाग्गच्छति न मनो न विद्मो न विजानीमो परतत्त्वं केनापि वाग्वैभवेन मनसा वचसा वा ज्ञातुं न शक्यं कथम् विज्ञातारं वा रेकेन विजानीयात् यः सुतं विज्ञाता तद्वचोभिः तस्य निरूपणं न शक्यते तो इत्यादि उपनिषदवाक्यैः परतत्त्वं केनापि वाग्भवेत् यद् तद्रूपां त्वां कथमहं ज्ञातुं प्रभो इति स्वसामर्थ्यं चिन्तयन् केवलं शरणं प्रपद्य इति ग्रन्थकर्तुराशयः साम्प्रतं प्रकाशार्णव रूपशिवस्य तरङ्गरूपतां शक्तेः सम्प्रतिपादयन् कुलस्वरूपम् उद्घाटयन् शक्तिं स्तौ प्रकाशार्णवः शिवः कीदृशः निस्तरङ्गः निस्तरङ्गः शिवः शिवे तरङ्गायमाना शक्तिः सुशिक्षोन्वेषोल्लासः सुशिक्षोल्लासः यद्वा स्वातन्त्र्यशक्तिः यदुल्लासः ज्ञानेच्छा क्रिया इत्यादीनां यः उल्लासः तत्प्रतिपादयन् कुलस्वरूपम् उद्घाटयन् शक्तिं स्तौति अकुलस्य तु नास्त्येव क्वचित् उद्घाटनम् अकुलस्य कुलातीतस्य तत्र स्वसंवेद्यत्वात् स्वप्रकाशात्मकत्वात् तत्र नास्ति किमपि ज्ञात्र तत्र ग्राह्यग्राहकत्वं तत्र न भवति किन्तु कुलावच्छिन्नस्य कौलिनी ऊर्मिः कौल इति यत् कुलं त्रिविधमं यत्तद् प्रभो यत् कुलं त्रिविधमं तद्भवो यत्कुलं त्रिविधमं तद्भवो यः प्रकाश उपलक्ष्यते महान् यः प्रकाश उपलक्ष्यते महान् तत्र यो निखिलकल्पितोर्णवः तत्र यो निखिलकल्पितोर्णव त्वं यदूर्मिरसि कृत्य लालसा त्वं यदुम् ऊर्मिरसि कृत्य लालसा ऊर्मिः तरङ्गाः तरङ्गायमाणाः लहर्याः तद्लहर्याः निर्विकल्पे स्वप्रकाशात्मनि कुतस्मात् समायाता कृत्यलालसया पञ्चकृत्यलालसया सृष्टिस्थितिलयतिरोधाननुग्रह अनुग्रहादि विधौ यत् स्पन्दनं भवति ऊर्मीणां यत् लहर्यः जायन्ते समुद्रे तरङ्गायमाने समुद्रे और निस्तरङ्गः समुद्रः भवति प्रकाशात्मा तो त्रिविधं कुलं मम्मति त्रिकुलं त्रिविधं कुलं भवति कुलम् अकुलं कुलाकुलं कुलोत्तीर्णं कुलं कुलोत्तीर्णं कुलावच्छिन्नम और कुलम कुलम च परमेश्वरस्य शक्तिः सामर्थ्यमूर्धता स्वातन्त्र्यमोजोवीयं च पिण्डं संवित् शरीरे कुलम इति अत्र स्वातन्त्र्यम् ओजो ओजः वीर्यम् और पिंडः संवित् शरीरकम ये त्रिविधम कुलम इति अत्र उक्तम् एकोनत्रिंशत् आङ्के कुल शब्दस्य अनेके अर्थाः प्रकटीकृता अत्र कुलम हि परमाशक्तिः अन्यत्र अकुलं शिव इत्याहुः कुलम शक्तिः उदाहरता और कुलाकुलं तयोः सामरस्यं कुलम अकुलं कुलाकुलम् एवं त्रिविधं भवति कुलं मम मते अन्यत्र तु कुलं सजातीय समूह जानामि इति तमेव भान्दमनुभाति तत्समस्तं जगत् अत्र त्रिविधं कुलं किं भवति तत्र त्रैविध्यं बहुविधा व्याख्यातम् अनेन व्याख्यातेन श्वः अस्य विचारः भविष्यति अस्य यदि संगति अनेन शोभनं न भवेत् कुलार्ण कौलार्णवानंद घनोर्मिरूपं निखिल कल्पितो अर्णवः कौलार्णवानंद घनोर्मिरूपाम् उन्मेषमेषो भयभाजयन्त निलीयते नीलकुलालय्या तां सृष्टिकालीं सततं नमः तो त्वं सृष्टिकालीरेव अत्र नास्ति कृत्यलालसा पञ्चकृत्यलालसया भवत्यां
चिदाम्बुधे यत् तरङ्गाः निस्तरङ्गे प्रकाशात्मनि यद् ज्ञानेच्छा क्रिया चित्परा इति तरङ्गाणां यदानीम् उद्भवः भवति तादृशी यदूर्मिरसि तत् त्वमेव तवैव स्वरूपम् इति इति स्तौति महाकविः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे स्वचिरामि स्वरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचगेत्यविधायिने चिदानन्दघनस्वात्मा परमार्थावास। Tolerance